गोविन्दस्य प्रियायुधं ज्वलत्वावकसङ्काशं सर्वशत्रुविनाशनं कृष्णाष्टमीं समाराभ्य यावत् कृष्णाष्टमी भवेत् देवं ध्यात्वा जपेन्मन्त्र मायुतानां चतुष्टयम् सुदर्शन महायन्त्रं वल्लभेन प्रकाशितं वैष्णवानां हि रक्षार्थं वैष्णवानां हिताय च यन्त्रमध्ये निरूपं च चक्रकारं च लिख्यते उत्तरागर्भरक्षी च परीक्षिता हिते रता ब्रह्मास्त्रनिवारणं च भक्तानां भयनाशनं वधं च दुष्टदैत्यानां खण्डं खण्डं च कारयेत् वैष्णवानां हितार्थाय चक्रं धारयते हरि पीताम्बरम्।